श्रीमन्नारायणीयम् दशकम् पदिमून् हिरण्याक्ष वदक हिरण्याक्षणीन् वदम् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द हिरण्याक्षं तावद्वरद भवदन्वेषण परं चरन्तं सां वर्ते पयसि निज जङ्गा परिमिते भवद्भक् गत्वा कपटपटु दीर्नारदमुनिः क्षणैरुचे नन्दन् दनुजमपि निन्दम् तव बलम् समायाविष्णुर्हरति भवदीयाम् वसुमतीम् प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वा स मुनिना दर्शितपतो भवन्तं सम्प्राप रणिदरमुद्यन्तमुदकात् अहोवारुण्योऽयं मृगयिति हसन्तम् बहुतरैः दुरुक्तैर्विद्यन्तम् दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दं श्राशिरसि चकितां स्वेन मखसा दा प्रसवमुदयुङ्क्ता गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नत गदो नियुद्धेन क्रीडन् गटगटरवोद्गुष्टवीयत रणलोकौत्सुक्यान् मिलति सुरसङ्गे द्रुतममुं निरुन्ध्य सञ्ज्ञातः प्रथममिति दात्रा जगदिशि गदोन्मर्दे तस्मिन् तव खलु गदायां दिति भुवो गदा टिति पतितायाम कभोगो मृदस्मेरास्य दनुजकुलनिर्मूलनचनम् महाचक्रं स्मृत्वा करबुवि रुरुचिषे ततः शूलम् कालप्रतिमरुषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्र समारुष्टो मुष्ट्या सकलु खलु वितुदं स्वां समतनो गलन् माये माया किल जगन्मोहनकरीः भवक्रज्योतिष्कणलवनिपातेन विदुते ततो मायाचक्रे मनसं। गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः महाकाय सोऽयं तव करसरोजप्रमतितो गलद्रक्तो तद त्वामुद्दामप्रमदबर विद्योतिहृदया का मुनीन्द्र सान्द्राभिस्तुतिभिरनुवर्णद्वरतनुं त्वचि छन्दो रोमस्वपि सृगपि वदनी चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसा विभोसो ीर्यं वरद गलदेशेऽप्युपसदक मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमणाका महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्त सुकरसविहारी मधुरिपो निरुन्ध्या रोगं मे सकलमपि वातालयपते श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द